જેને મારા દંડવત પ્રણામ છે અને સર્વે વૈષ્ણવને જય શ્રી કૃષ્ણ. ગીતાના 12મા અધ્યાયમાં ભગવાન શ્રી કૃષ્ણ ભક્તિનું વર્ણન કરે છે. અતઃ દ્વાદશોऽધ્યાયઃ અર્જુન ઉવાચ એવં સતતયુક્તાયે ભક્તાસ્માં પરિભાષતે યે ચાપ્યક્ષરમવ્યક્તં તેષાં કે યોગવિત્તમાઃ. શ્રી ભગવાન ઉવાચ મય્યાવેશમનો યે માં નિત્યયુક્તા ઉપાસતે શ્રદ્ધયા પરયોગેતાઃ તે મે યુક્તતમા મતાઃ. ये त्वक्षरमनिर्देशम् अव्यक्तं परिभाषते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम् देववद्भिरमुच्यते. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्. अतो मय्येव मनः धत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अथ ऊर्ध्वं न संशयः. अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम्. अभ्यासे योगेन ततो मामिच्छाप्तुं धनञ्जयः. अभ्यासेऽभ्यासमर्थोऽसि मत्कर्म परमो भव. मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि. इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम 12मोऽध्यायः. આપશ્રીના ચરણોમાં મારા દંડવત પ્રણામ અને ઉપસ્થિત સર્વે વૈષ્ણવને મારા જય શ્રી કૃષ્ણ. શ્રી પુરુષોત્તમ યોગના સ્મરણ માત્રથી શ્રી કૃષ્ણ આપણી શ્રદ્ધા ભક્તિ અને વિશ્વાસ દૃઢ બને છે. ઓમ નમો ભગવતે વાસુદેવાય. શ્રી વામદેવાય નમઃ. उत्क्रामन्तस्थितं वापि भुजानं वारुणानितं विहङ्गानामुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा. यदन्तो योगिनश्वैनं पश्यत्यात्मन्यवस्थितं यदन्तोऽप्यकृतात्मानो नैनं पश्यत्यचेतसः. यदा नित्यगतं तेन जगद्भासयते किलं यच्चन्द्रमसि यच्चाग्नं तत्तेजो गामाविश्यभूतानि धारयाम्यहं तथा पश्यामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं यदि सन्निविष्टो नन्तरस्मृतिज्ञं न कोऽहं च वेदेश्च सर्वे रहमेव वेदो वेदान् वेदविदेव चाहं द्वाविमौ
क्षणक्षणं क्षणं सर्वाणि भूतानि उच्यते उत्तमपुरुषस्त्वन्यः परमान् वेद्यदायत यो लोकत्रयमावेश्य ईभतव्य ईश्वरः यस्माक्षरातीतोऽहम् अक्षरादपि चोत्तमम् अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो मामेवाहं जानाति पुरुषोत्तमः स सर्वविद्भजति न सर्वभावेन भारत इति गुह्यतमं शास्त्रम् वेदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यस्य भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां पञ्चदशोऽध्यायः श्रीकृष्णार्पणमस्तु श्रीपुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। जय श्री कृष्ण।